चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे आगीशाद्याः सुमनसः सर्वार्थानां वक्रमे यन्नत्वा कृतकृत्याश्चस्तन्नमामि गजाननं शारदा शारदाम्भोजवदनावदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओं नमः पाणिनिगाध्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदायकर्तृभ्यो वंश ऋषिभ्यो महद्भ्यो मुनिभ्यो गुरुभ्यः। ఈరోజు అత్సంధి ప్రకరణం ప్రారంభించుకుంటున్నాం. దీంట్లో మొట్టమొదట సూత్రం ఇకోయణచి ఇకః ఎణ్ అచి ఇది పదచ్ఛేదః. ఇకః ఎణ్ అచి నామ పదత్రయం, పదత్రయాత్మకమిదం సూత్రం. ఇకః ఇతి షష్ఠ్యంతం పదం, ఎండితి ప్రథమాంతం పదం, అచి ఇతి సప్తమ్యంతం పదం. ఇక్ ప్రత్యాహారః మాహేశ్వర సూత్రేషు ఐవుణ్ ఇత్యత్ర ఇకారాత్ రులుక్ ఇత్యత్ర కకార పర్యంతం ఇక్కితి ప్రత్యాహారః. నామ ఈ ఉ రు లు ఏతే చత్వారः ఈ ఉ రు లు ఏతే చత్వారः ఇకః భవంతి. ఇక్కితి ప్రత్యాహారేణ ఏతే చత్వారः స్వీక్రియంతే. ఎణ్ యవరట్ హయవరట్ ఇత్యత్ర యకారాత్ లణ్ ఇత్యత్ర నకార పర్యంతం ఎణ్ ఇతి ప్రత్యాహారः. యా వా రా ల ఏతే వర్ణాः ఎణ్ ప్రత్యాహారేణ ఉచ్యంతే. అచి అచ్ అయోని చతుర అకారాత్ అయౌచ్ ఏవోం అయౌచ్ చకార పర్యంతం అయౌచ్ చతుర చకార పర్యంతం అచితి ప్రత్యాహారః. నామ ఆ ఈ ఉ రు లు ఏ ఓ ఐ ఔ ఏతే అచః భవంతి. అచి ఇది సప్తమ్యంతం, ఇకః ఇది షష్ఠ్యంతం, ఎణ్ ఇది ప్రథమాంతం, అచి ఇది సప్తమ్యంతం. ఇకః ఇది షష్ఠ్యంతం, అతః షష్ఠీ స్థానే యోగా పరిభాషా ప్రకరణే ఉక్తం. అనిర్ధారిత సంబంధ విశేషా షష్ఠీ స్థానే యోగా బోధ్యా ఇత్యుక్తం. అతః ఇకః ఇత్యనేన స్థానే ఇత్యస్య యోగः భవతి. అతః ఇకః స్థానే ఇతి. అనంతరం అచి ఇతి సప్తమ్యంతం పదం. పరిభాషా ప్రకరణే తస్మిన్ ఇతి నిర్దిష్టే పూర్వస్యా ఇది పరిభాషా సూత్రముక్తం. సప్తమీ నిర్దేశేన విధీయమానం కార్యం వర్ణాంతరేణ అవ్యవహితస్య పూర్వస్య
बोध्यम् इत्युक्तं तत्र। अतः अत्र अचीति सप्तम्यन्तं पदं दृश्यते। अतः किं वक्तव्यं? सप्तमीर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य। अतः अचीत सप्तम्यन्तम् अस्ति इति कृत्वा अच अव्यवहित पूर्वस्य, वर्णान्तरेण अव्यवहितस्य पूर्वस्य इति खलु अचीति सप्तम्यन्तं दृश्यते। अतः अच अव्यवहित, अच अव्यवहित पूर्वस्य इकः स्थाने यण् स्यात् इति सूत्रार्थः। अचव्यवहित पूर्वस्य इकः नाम तत्र किं भवति? अच अचः पूर्वं इक् भवति, अर्थात् इकः परत्वेन अच भवति। तथैव खलु अचः पूर्वस्य इकः इत्युक्ते तत्र पूर्वम् इक् भवति, अनन्तरम् अच भवति। तदानीम् अचः पूर्वस्य इकः इति समन्वयः भवति। अतः अर्थे अत्र किम् उक्तम्? अचि परे इत्युक्तम्। नाम यदा इकः अचुपरकत्वं भवति तदा इकः स्थाने यण् स्यात् इत्यर्थः। यदा इकः अचुपरकत्वं भवति तदानीम् इकः स्थाने यण् स्यात्। तदेव शास्त्रीयरीत्या किमुच्यते? अजव्यवहितपूर्वस्य इकः स्थाने यण् स्यात्। स्थानशब्दस्य अर्थः इतः पूर्वमुक्तं, स्थानञ्च प्रसङ्गः। अतः किमक्तव्यम्? अजव्यवहितपूर्वस्य इणः उच्चारणप्रसङ्गे यण् भवति। स्थाने, इकः स्थाने नाम इकः प्रसङ्गे। अतः अजव्यवहितपूर्वस्य इकः उच्चारणप्रसङ्गे यण् भवति इत्यर्थः भवति। इकः स्थाने यण् स्यात् अचि संहितायां विषये इत्युक्तम्। संहितायाम् इत्यधिकारः, तस्मिन् अधिकारे इदं सूत्रं वर्तते। अतः संहितायां विषये, तत्र संहिता नाम किम्? इतः पूर्वमुक्तं परस्सन्निकर्षः संहिता, वर्णानाम् अतिशयितः सन्निधिः संहिता संज्ञः स्यात्। तत्रैव उक्तम् अतिशयितः सन्निधिः इत्युक्तौ अर्धमात्राकालव्यवधानमेव। नाम यत्र वर्णानाम् अर्धमात्राकालं व्यवधानमेव भवति तत्र संहिता भवति। अतः तादृशसंहिता विषये नाम संहितायां प्रवर्तमानायाम् इत्यर्थः। संहितायां सप्तमी खलु, अतः संहितायां प्रवर्तमानायाम् इकः अजव्यवहितपूर्वस्य इकः स्थाने यण् स्यात्, नाम इगुच्चारणप्रसङ्गे यण् स्यात् इत्यर्थः। इकः स्थाने यण् स्यात् अचि संहितायां विषये। साधारणतया अचि परे इति वदामः। अचि परकत्वं नाम कथम्? इदानीम् अत्र अर्थः कथम् उक्तः? अजव्यवहितपूर्वस्य इकः इत्युक्तं। यदा इक् पूर्वं भवति तस्य अच् परत्वेन भवति। अतः इकः स्थाने यण् स्यात् अचि परे इति साधारणतया अर्थः उच्यते। वस्तुतः कथं वक्तव्यं? संहितायां विषये अजव्यवहितपूर्वस्य इकः उच्चारणप्रसङ्गे
यण् स्यात् इत्यर्थः वक्तव्यः। सुधी उपास्यः इति सूत्रम्। सुधी सुधी शोभनाधीः यस्य सः सुधीः सुधियौ सुधियः सुधीभिः उपास्यः सुधीभिः पंडितैः उपास्यः सेव्यः पूजनीयः इत्यर्थः। नाम समस्तं पदं समस्तपदे समासपदं समस्तपदं नाम समासपदे सुधी उपास्या इत्यत्र सुधी इत्यत्र ईकारः अस्ति, उपास्यः इत्यत्र आदौ उकारः अस्ति। उकारः अच् अजव्यवहितपूर्वस्य सुधी इत्यत्र विद्यमानस्य ईकारः इक्, अतः विद्यमानस्य इकः ईकारस्य स्थाने यण् स्यात् इत्यर्थः। अत्र इतः पूर्वम् उक्तं मया विधिसूत्रेषु साधारणतया उद्देश्यं विधेयं निमित्तम् इति एतत् त्रयं भवति। उद्देश्यं विधेयं निमित्तम्। अनेन सूत्रेण किमुच्यते इति चेत् यण् विधीयते, अतः विधेयः यण् भवति। यण् कम् उद्दिश्य विधीयते, इकम् उद्दिश्य यण् विधीयते, अतः इकः उद्देश्यं भवति। इकिति उद्देश्यं, यण्णिति विधेयं। कदा भवति? अचि। यदा अचः पूर्वत्वेन इक् भवति तदा यण् भवति, अतः तत्र निमित्तम् अच् भवति। एवञ्च एतत् त्रयम् इक् उद्देश्यं, यण् विधेयम्, अच् इति निमित्तम्। इदानीं कश्चन अंशः अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रम् इतः पूर्वं गतं संज्ञाप्रकरणे। तत्र किमुक्तम्? अण् उदित् सवर्णस्य संज्ञा स्यात्, अप्रत्ययः प्रतीयते विधीयते इति प्रत्ययः अविधीयमानः अण् उदिच्च सवर्णस्य संज्ञा स्यात् इत्युक्तम्। अतः अविधीयमानः अण् अण् इति प्रत्याहारः अत्र अण् परेण नकारेण इत्युक्तम्। अतः अकारात् प्रभृति लण् इत्यत्र विद्यमान नकार पर्यन्तम् अण् प्रत्याहारः। एते इकः अण् प्रत्याहारे अन्तर्भवन्ति, नाम तत्रैव सन्ति। अयूण् इत्यत्र अकारात् लण् इत्यत्र नकार पर्यन्तम् अण् प्रत्याहार, तत्र मध्ये एव इकः सन्ति, इ उ रु लु इति। अतः अविधीयमान अत्र इकः अविधीयमानाः भवन्ति। कुतः उद्देश्याः एते? विधीयमानः यण्, अतः इक् उद्देश्यं भवति न तु विधेयम्। अतः अविधीयमानः अण् भवति इक्। अविधीयमानाः अणः सवर्णस्य संज्ञा स्यात् इत्युक्तम्। अतः अत्र विद्यमान इ उ रु लु एते इकः स्वसवर्णान् स्वीकरिष्यन्ति, स्वसवर्णान् स्वीकुर्वन्ति। तदानीं किं भवति? इ इति आ इति 18 भेदाः, तथा इकार उकारौ ऋकारस्य 30 एवं लुकारोऽपि इति तत्र उक्तम्। अतः अत्र विद्यमान इकारेण 18 भेदाः
स्वीक्रियन्ते। इकारः 18 भेदः। एवं उकारः, ऋकारः 30, एवं लुकारोऽपि। नाम ऋकार लुकारयोः रुल्वर्णयोर्मिधस्सावर्ण्यं वाच्यम् इति सवर्णसंज्ञा उक्ता। अतः ऋकारस्य 18, लुकारस्य 12, एवम् आहत्य 30 भेदाः। एवञ्च षट्षष्टिः 60, षट्षष्टिः 66। इकारः 18, उकारः 18, ऋकारः, लुकारः 12। एवञ्च या वा रा ला एते 4 एव भवन्ति। इकः कः भवति? इकः स्थाने यकारो भवति वा? तत्र इ लु इकारस्थाने एण् स्यात् इत्युक्तौ इकार यकारः भवति वा? लुकारः 4 अपि एणः एव। एण् कः भवति इति सन्देहे तत्र समाधानं लिखति। स्थानत आन्तर्यात् ईकारस्य यकारः। स्थानतः आन्तर्यात् इकारस्य इचुवेशानां तालु, अतः इकारः तालव्यः। उपपद्मानयानाम् ओष्ठौ, अतः उकारः ओष्ठ्यं भवति। ऋटुरषाणां मूर्धा, ऋकारः मूर्धन्यः भवति। ऋतुलसानां दन्ताः, लुकारः दन्त्यः भवति। एवं रीत्या अकार इकारः तालव्यः, उकारः ओष्ठ्यः, ऋकारः मूर्धन्यः, अलुकारः दन्त्यः। एवमेव एण् विषये अपि आलोचना कर्तव्या। यकारः इचुयशानां तालु, ईचुय यकारस्य तालुस्थानम्, अतः यकारः तालव्यः। एवं वकारः, वकारस्य दन्तोष्ठम्, अतः वकारस्य ओष्ठं स्थानम्। अनन्तरं ऋकारः, अत्र या वा रा रेभः, ऋटुरषाणां मूर्धा, अतः रेभः मूर्धन्यः। एवं लकारः ऋतुलसानां दन्ताः, अतः लकारः दन्त्यः। एवञ्च स्थानसाम्यं, स्थानतः आन्तर्यात्, नाम आन्तर्यं नाम सादृश्यं। स्थानतः आन्तर्यात् सादृश्यात् ईकारस्य यकारः भवति। कुतः? ईकारः तालव्यः, यकारः तालव्यः, अतः ईकारस्य स्थाने यकारः भवति। यत्र अनेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः इत्यपि उक्तं। तत्र यत्र कुत्रापि अनेकविधम् आन्तर्यं स्यात्, नाम स्थानतः आन्तर्यं, मात्र उच्चारणकालतः आन्तर्यं, एवं रीत्या प्रयत्नतः आन्तर्यं, अर्थतः आन्तर्यं, एवं रीत्या बहवः भवन्ति। तादृशस्थले स्थानतान्तर्यमेव बलीयम् इत्युक्तम्। अत्र केवलं स्थानतः एव आन्तर्यं लभ्यते। स्थानतः ईकारस्य यकारः
सदृशः भवति। अतः ईकारस्थाने यण् कः भवति? यकारः भवति। तदेव अत्र एकवारम् अन्यत् दर्शयिष्यते। इदानीं पश्यन्तु, तत्र इ उ रु लु एते इकः। इकारस्य स्पष्टार्थम् एवं दर्शयिष्यते। इकारस्य तालुस्थानं, यकारस्यापि तालुस्थानं, उकारस्य ओष्ठमस्थानं, वकारस्य ओष्ठमस्थानं, ऋकारस्य मूर्धास्थानं, रेफस्यापि मूर्धास्थानं, लुकारस्य दन्तः, लकारस्य दन्तः। अतः इकार यकारयोः स्थानसाम्यं दृश्यते। अतः स्थानसाम्यात् ईकारस्य स्थाने यकारः भवति। ईकारस्य स्थाने यकारः भवति। सुधि सुधु ई उपास्यः, ईकारस्य यकारः। सुधु यु उपास्यः किं भवति? सुध्युपास्यः। सुधु उपास्यः सुध्युपास्यः तत्रैव लिखितुं शक्यते अथवा अत्र लिख्यते। सुध्युपास्यः। धकारस्य यकारः, सुधी उपास्यः, आदौ सुधी उपास्यः इति भवति। तत्र सुधी उपास्यः, तत्र ईकारः, ईकारस्थाने ईकारः अत्र दृश्यते, ईकारस्थाने यकारः। सुधु उपास्यः सुध्युपास्यः। अतः अत्र अजव्यवहितपूर्वस्य उकार तस्य अव्यवहितपूर्वे इकारः अस्ति। अतः अजव्यवहितपूर्वस्य ईकारस्य स्थाने यकारः। अतः सुधु यु उपास्यः सुध्युपास्यः इति भवति। एवं रीत्या तत्र ज्ञातव्यं। सुध्युपास्यः इति जाते अनन्तरं చూడండి, పశ్యంతు। इकः स्थाने यणि स्यादचि संहितायां विषये सुधी उपास्यः इति स्थिते
स्थानतः आन्तर्यात् ईकारस्य यकारः शुद्ध्यो उपास्यः इति जाते। अत्र अपि च किञ्चित् उच्यते। इकः यण् इत्यत्र इकः अविधीयमानः, अत्र इकः अविधीयमानाः भवन्ति, अतः स्वसवर्णान् गृह्णन्ति, अतः षट्षष्टिः इकः भवन्ति। यण् चत्वारः एव सन्ति, अतः तत्र स्थानतान्तरितं यातु ईकारस्य यकारः इत्युक्तम्। अत्र अन्यथा अपि वक्तुं शक्यते। कथमिति चेत् इकारः उकारः ऋकारः लुकारः इति जातिनिर्देशः, नाम इत्वजातिः। अत्र इकारेण इत्वजातिः स्वीक्रियते। जातौ व्यक्तयः बहवः भवन्ति, नाम इत्वजातिः। तत्र इकारस्य 18 भेदाः सन्ति, तथापि सर्वे अपि एकजातीयाः एव। एवं भारतदेशे बहवः जनाः सन्ति, तत्र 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 राष्ट्रेषु प्रदेशेषु बहवः जनाः सन्ति, परन्तु सर्वे अपि भारतीयाः एव। नाम जातिनिर्देशे सर्वेषाम् एकत्वमेव, व्यक्तयस्तु भिन्नभिन्नाः भवन्ति। तद्वत् अत्र इकारः जातिनिर्देशः इति चेत् यद्यपि 18 भेदाः सन्ति, तथापि सर्वे अपि इत्वजात्या एव उच्यन्ते। एवमेव उकारः उत्वजातिः, ऋत्वजातिः, लुत्वजातिः। यदा जातिनिर्देशः इति स्वीक्रियते तदानीं तत्र 4 एव सन्ति, इ उ रु लु इति। यणः अपि 4 एव सन्ति। तदानीं यथा संख्यमनुदेशः समानाम् इति अन्यत् सूत्रं वर्तते, अस्माकम् उपरि आगच्छति। इदानीम् एतावत्पर्यन्तं नोक्तम्, अनन्तरम् उच्यते तत् सूत्रम्। यथा संख्यम् अनुदेशः, अनुदेशः अनुसृत्य उपदेशः। यथा संख्यं, संख्याम् अनतिक्रम्य यथा संख्यं। यथा संख्यं नाम संख्यानुसारेण उपदेशः। तदानीं समानां नाम समसंख्याकानाम् उपदेशः भवति। उपदेशः नाम विधानं। यदा समानसंख्या वर्तते, समानानां संख्यानां यथासंख्यम् उपदेशः भवति। तदानीं किं भवति? अत्र उद्देश्यरूपेण 4 सन्ति, विधेयरूपेण अपि 4 एव सन्ति। अतः उद्देश्य विधेययोः समानसंख्या अस्ति। तत्र इक् उद्देश्यं यण् विधेयम् इति वदामः। इक् इत्यत्र जातिनिर्देशे 4 एव सन्ति, यण् इत्यत्रापि 4 एव सन्ति। अतः उद्देश्य विधेययोः समसंख्याकत्वेन यथासंख्यम् आदेशः स्वीकर्तुं शक्यते। अतः तत्र प्रथमः इकारः, अत्र प्रथमः यकारः, तत्र द्वितीयः उकारः, अत्र द्वितीयः उकारः, तत्र तृतीयः ऋकारः, अत्र तृतीयः रेफः, तत्र चतुर्थः लुकारः, अत्र चतुर्थः लकारः। अतः यथासंख्यरीत्या तत्र आदौ विद्यमानस्य ईकारस्य यकारः भवति। एवं रीत्या यथासंख्यसूत्रेणापि वक्तुं शक्यते।
इति अपरः मार्गः। एवञ्च ईकारस्य यकारः आगतः, शुद्ध यु उपास्यः। यदि संकलनेन उच्चारणं कुर्मः तदानीं शुद्ध्युपास्यः इत्येवं भवति। परन्तु तत्र वर्णानां क्रमः ज्ञातव्यः। तत्र शुद्ध धकारानन्तरम् ईकारः स्यात्, ईकारस्थाने यकारः आगतः, अतः शुद्ध यु उपास्यः इत्येतावत् पर्यन्तं जाते। अनन्तरं वदति अनचिचा। अत्र अचोरहाभ्यां द्वे इति सूत्रात् तु अचः इति द्वे इति च अनुवर्तते। एवं यरोनुनासिके अनुनासिको वा इति सूत्रात् तु यरः वा इति अनुवर्तते। अचः इति पंचम्यन्तम्। तस्मादित्युत्तरस्य पंचमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम् इत्युक्तम्। अतः अचः परस्य इत्यर्थः भवति। यरः, अचः परस्य यरः, द्वे नाम द्वित्वं, वा स्तः, तत्र द्वे इति द्विवचनम्, अतः स्तः इत्युक्तम्। अचः परस्य यरः द्वे वा स्तः, वा विकल्पेन इत्यर्थः वा शब्दस्य। यरः द्वे विकल्पेन स्तः नाम तत्र यर् एकः वर्णः भवति तस्य द्वित्वं भवति इति तात्पर्यम्। वयं द्वित्वमिति व्यवहारं कुर्मः। अचः परस्य यरः द्वे वा स्तः। अनन्तरं न तु अचि। सूत्रे अनचि च इति वर्तते। अनचि, अचि न इति अनचि, अचि न भवति इति अनचि। अतः अचि न इति अక్కడ अर्थः तत्र अचि न इति अर्थः लिखितः। अचः परस्य यरः द्वे वा स्तः न तु अचि। न तु अचि इत्यस्य अचि परे यरः द्वित्वं न इति तात्पर्यम्। इदानीम् उपरि एकवारं पश्यन्तु। सुधी उपास्यः इति वर्तते। एतत् अहं दर्शयामि। एवं सुधी उपास्यः, ईकारस्य यकारः आगतः, शुद्ध यु उपास्यः। अत्र शुद्ध यु उपास्यः ईकारः
यकारः ईकारस्थाने आगतः। इदानीं सूत्रं किमुच्यते इति चेत् अनचिचा अचः परस्य यरः द्वे वा स्तः। तत्र दृश्यते खलु अच् सु न दृश्यते महोदय, न दृश्यते वा? तत्र शेर् न कृतं वा? इदानीं पश्यन्तु, तत्र सुधी उपास्यः इत्युक्तम् ईकारस्य यकारः इको सूत्रेण सुध यु उपास्यः। इदानीम् अनचिचा सूत्रं किं वदति? अचः परस्य यरः द्वे वा स्तः। अत्र अच् सु इत्यत्र उकारः अच्, सु इत्यत्र उकारः अच्, उकार अनन्तरं धकारः अस्ति। धकारः यर् भवति, यर् प्रत्याहारः। हयवरट् इत्यत्र यकारात् प्रभृति र् शशसर् इत्यत्र रेफपर्यन्तं यर्, अतः धकारः यर् भवति। उकारात् अनन्तरं धकारः अस्ति, तदनन्तरं यकारः अस्ति, यकारः अच् न भवति। पूर्वस्मिन् पङ्क्तौ धी इत्यत्र ईकारः अच्, तत्र सु इत्यत्र उकारः, उकारस्य अनन्तरं धकारः यर्, परन्तु धकारस्य अनन्तरम् ईकारः अस्ति। अत्र किमस्ति? ईकारस्थाने यकारः आगतः, अतः हल् अस्ति, अच् नास्ति। अतः अनचिता इति सूत्रेण अत्र अचः परस्य यरः द्वे वा स्तः इत्युक्तत्वात् धकारस्य द्वित्वं भवति। अचः परस्य सु इत्यत्र उकारः अचु, ततः परस्य धकारः परः धकारः यर्, अतः तस्य द्वित्वं भवति। तत्र सूत्रे किमुक्तम्? अचः परस्य यरः द्वे वा स्तः न तु अचि। यदि अच् परकत्वेन वर्तते तदानीम् एतद्द्वित्वं न भवति। यदा अच् परकत्वं न स्यात् तदानीमेव द्वित्वं भवति। परन्तु सूत्रे अजुभिन्ने नाम हलि वर्णानां पक्षद्वयमेव भवति खलु, अचः हलः। अजुभिन्ने हलि परतः द्वित्वं भवति इति नोक्तम्। सूत्रस्य अर्थः सः न। सूत्रे किमुक्तम्? अचः परस्य यरः द्वित्वं वा विकल्पेन भवति इत्येतावता एव उक्तम्। अनन्तरम् अनचि इत्यस्य अर्थः कः? अचि न भवति इत्यर्थः। यदि तत्र अच् भवति चेत् परत्वेन तदानीं द्वित्वं न भवति। द्वयोर्भेदः कः इति चेत् यत्किञ्चित् परकत्वाभावेपि धकारस्य द्वित्वम् आगच्छति, कदाचित् अन्ते भवति, तदनन्तरं यत्किञ्चिदपि यः कोऽपि वर्णः नास्ति, तदानीम् अचः परस्य यरः द्वित्वं भवति। अतः अत्र अर्थः अचः परस्य यरः द्वे स्तः इत्येव अर्थः, अजुभिन्ने परतः इत्यर्थः न। नाम अनचिचा इति सूत्रे वाक्यद्वयमस्ति। प्रथमं वाक्यम् अचः परस्य यरः द्वे स्तः इति प्रथमभागः, द्वितीयभागः
अचि परे द्वित्वं न इति द्वितीयभागः। संस्कृतभाषायां नैचनेन तत्र प्रकारद्वयम् उच्यते। पर्युदासः प्रसज्य प्रतिषेधः इति। पर्युदासः पर्युदासः स विज्ञेयः यत्रोत्तरपदे ननयो प्रसज्य प्रतिषेधोऽयं क्रियया सह यत्र नयो इत्येकः श्लोकः वर्तते। यत्र उत्तरपदेनैव नय अन्वेति तत्र पर्युदासः। न ब्राह्मणः अब्राह्मणः न अश्वः अनश्वः नै तत्पुरुषः। तत्र नै उत्तरपदेन अश्वशब्देन अथवा ब्राह्मणशब्देन वा अन्वेति। नाम ब्राह्मणभिन्नः इत्यर्थः। न अश्वः न अश्वः अनश्वः अश्वभिन्नः इत्यर्थः। यत्र नय क्रियापदेन अन्वेति तत्र प्रसज्य प्रतिषेधः इति। अत्र अनचि इत्यत्र तदेव वर्तते। अनचि इत्यत्र अचि न भवति इति अनचि। अचि न भवति इति अनचि। अचि न भवति न इति भवति इत्यनेन अन्वेति। अचिच्य इत्यनेन न अन्वेति। अचित्येन इत्यनेन अन्वेति चेत् अर्थः कः भवति? न अचु अनचु नाम अचु भिन्नः। सप्तमी अजुभिन्ने अजुभिन्ने परतः अचः परस्य यरः द्वे वास्तः इत्यर्थः लभ्येत यदि पर्युदासः स्यात्। परन्तु अत्र पर्युदासः नोक्तः, प्रसज्य प्रतिषेधः स्वीक्रियते। अतः अर्थः कथं लिखितः? अचः परस्य धकारस्य द्वित्वः भवति। अदे तदेव अचः परस्य यरः द्वे स्तः द्वित्वं भवति। अनन्तरवाक्यम् अचि यरः द्वित्वं न भवति इति। तत्र द्वित्वनिषेधः। पूर्वभागेन द्वित्वविधानं, द्वितीयभागेन अचिपरतः द्वित्वनिषेधः। एवं रीत्या यत्र कुत्रापि उच्यते चेत् सः प्रसज्य प्रतिषेधः। प्रसज्य नाम विधेः प्रसक्तौ तस्य निषेधः उच्यते। यदा यरः द्वित्वं प्रसक्तं भवति अचिपरकत्वेन तस्य निषेधः उच्यते। अचिपरतः द्वित्वं न भवति इति। अतः उपरि सुधी इत्यत्र धकारानन्तरम् ईकारः वर्तते तत्र आदौ। अत्र सु इत्यत्र उकारः अचु, ततः परं धकारः यर्, ततः ईकारः वर्तते। अतः अचिपरतः धकारस्य द्वित्वं न, अतः तत्र द्वित्वं न भवति। यदा ईकारस्य यकारः आगतः तदानीम् अचिपरकत्वं नास्ति। अतः सु इत्यत्र उकारः अचु, ततः परस्य धकारस्य विकल्पेन द्वित्वं भवति इत्यर्थः सिद्धः। असूर्यं पश्या राजदाराः इति वर्तते। असूर्यं पश्याः, प्राचीनकाले क्षत्रियकन्यकाः सूर्यं न पश्यन्ति स्म, नाम बहिः न आगच्छन्ति स्म। अतः तासां नाम असूर्यं पश्याः। सूर्यं न पश्यन्ति, न इति पश्यन्ति इत्यनेन अन्वेति, परन्तु तत्र समासः असूर्यं पश्याः। न इति पश्यन्ति इति धातुना अन्वेति। एवं
यदा नय क्रियया अन्वेति तदा प्रसज्य प्रतिषेधः इत्युच्यते। यदा नय उत्तरपदेन अन्वेति तदा पर्युदासः इत्युच्यते। अतः अत्र प्रसज्य प्रतिषेधः स्वीकृतः। अतः प्रथमवाक्यस्य अचः परस्य यरः द्वे स्तः इत्यर्थः। अनन्तरवाक्यस्य अचिपरे यरः द्वित्वं न भवति इति द्वित्वनिषेधः। एवञ्च अत्र अचिपरकत्वं नास्ति इति कृत्वा धकारस्य द्वित्वं प्राप्तम्। एवं स्थिते अनन्तरम् अनचिचा अचः परस्य यरो द्वे वा स्तः न तु अचीति धकारस्य द्वित्वम्। अत्र द्वित्वम् आगच्छति। अनन्तरं किं वदति? अत्र द्वित्वं कुर्मः, परन्तु मध्ये तत्र विचारः क्रियते। स्थानिवदादेशो अनल्विधौ। स्थानिवत् आदेशः, स्थानिवत् आदेशः अनल्विधौ न अल्विधौ, अनल्विधौ। अत्रापि तथैव। तत्र अनचि इत्यत्र अचि न इत्युच्यते। एवमेव अत्रापि अल्विधौ न अनल्विधौ। आदेशः स्थानिवत् स्यात्, आदेशः स्थानिवत् स्यात्, न तु स्थान्यलाश्रय विधौ, अलविधौ न भवति। अलविधि शब्दस्य अर्थः उच्यते स्थान्यलाश्रय विधौ इति। तदस्तु आदौ प्रथमभागः स्वीकर्तव्यः। स्थानिवत् आदेशः। अत्र किमभवतु? सुधी इत्यत्र ईकारः अस्ति, उपास्यः इत्यत्र उकारः वर्तते। अतः अजव्यवहितपूर्वस्य ईकारस्य स्थाने यकारः आगतः। ईकारस्थाने यकारः आगतः। अतः यकारः आदेशः, ईकारः स्थानी, ईकारः स्थानी भवति। ईकारस्य स्थाने आगतः यकारः आदेशः भवति। इदानीम् अत्र किमुच्यते? स्थानिवत् आदेशः। आदेशः नाम अत्र आदेशः यकारः, आदेशः यकारः। यकारः स्थानिवत् भवति नाम ईकारवत् भवति इति तात्पर्यम्। सुधी इति आदौ ईकारः वर्तते, ईकारस्थाने यकारः आगतः, अतः यकारः आदेशः, ईकारः स्थानी। सूत्रेण किमुच्यते? स्थानिवत् आदेशः। स्थानिवत् आदेशः। आदेशः यकारः स्थानिवत् भवति, ईकारवत् भवति। तथा उच्यते चेत् किम् अभवत्? अत्र विद्यमानस्य यकारस्य ईकारत्वम्, ईकारवत्वम् आगतम्। यकारः ईकारवत् भवति, तदानीम् ईकारः अच्, अतः यकारस्य अच्त्वम् आगतम्। स्थानिवद् भावेन आदेशस्य यकारस्य स्थानिवत्वम्, अत्र स्थानी ईकारः अच्, अतः
यकारस्य अच्त्वम् आगतं स्थानिवद्भावेन। यदा यकारः अचु भवति तदा पूर्वसूत्रे द्वितीयभागे किमुक्तम्? अचि न भवति इत्युक्तम्। यदि यकारस्य अच्त्वम् आगतं तदानीं द्वित्वं न भवति। अनचि च इत्यत्र अचः परस्य रः द्वे वा स्तः इति प्रथमभागः। द्वितीयभागे न तु अचि, अचुपरकत्वे यरः द्वित्वं न भवति इत्युक्तम्। इदानीं स्थानिवत् भावेन यकारस्य यदा अचत्वम् आगतं तदानीम् अचुपरकत्वं स्यात्। अचुपरकत्वे न तु अचि इत्युक्तं खलु, अनचि इति। अतः द्वित्वं न स्यात् इति आलोचना आगता। तथा आगते सति अनन्तरम् अस्मिन्नेव सूत्रे द्वितीयभागः वर्तते, अनल्विधौ। अनल्विधौ, अल्विधौ न। अल्विधिः नाम अलाश्रयो विधिः, अल्विधिः तस्मिन् अल्विधौ। अल्विधौ अयं स्थानिवद्भावः न भवति इत्यर्थः। अलाश्रय विधिः अत्र संदर्भवशात् अल् कः स्वीक्रियते चेत् यः स्थानि तद्रूपः अल् स्वीक्रियते। अतः स्थान्यलाश्रय विधौ, अलाश्रय विधिः नाम स्थान्यलाश्रय विधौ स्थानिवद्भावः न भवति इत्यर्थः। स्थानि अल् आश्रय विधौ। अत्र स्थानि ईकारः। इतः पूर्वम् उक्तं मया अल् शब्दः वर्णपर्यायः। यत्र कुत्रापि अल् इति आगतं चेत् अल् इत्यस्य अर्थः कः? वर्णः इत्यर्थः। अतः स्थानीभूत वर्ण आश्रय विधौ, स्थान्यलाश्रय विधौ नाम स्थानित्वेन यः वर्णः वर्तते तदाश्रय विधौ कर्तव्ये आदेशः स्थानिवत् न भवति इत्युक्तम्। तदानीं किं भवति? अत्र इतः पूर्वम् ईकारस्य यकारः आगतः, यकारः आदेशः, आदेशः स्थानिवत् स्यात्। अतः यकारस्य अचित्वम् आगतं। यदि अचित्वम् आगतं तर्हि द्वित्वं न भवति, नाम द्वित्वनिषेधः भवति इत्युक्तम्। द्वित्वनिषेधः कथं संक्रान्तम्? अत्र स्थानिधर्मं पुरस्कृत्य। आदेशः यकारः हल् एव, यकारस्य हल्त्वं वर्तते। यदा स्थानिधर्मः आदेशे आरोपितः तदानीम् अचित्वम् आगतम्। अतः द्वित्वनिषेधः कीदृशः स्यात्? स्थानि अल् आश्रय विधिः, स्थान्यलाश्रय विधिः। स्थानीभूतः यः अल्, यः वर्णः, अत्र स्थानीभूतः वर्णः ईकारः, तदाश्रय विधिः। ईकारे विद्यमान अचित्वमाश्रित्य अचुपरकत्वे द्वित्वं न भवति इति वदामः। अतः यदा स्थान्यलाश्रय विधिः भवति तत्र स्थानिवद्भावः न भवति इत्युक्तम्। अतः पूर्वभागेन अत्र स्थानिवद्भावः आगच्छति इति आलोचना। द्वितीयभागेन अयं विधिः स्थान्यलाश्रय विधिः। कः विधिः? द्वित्वनिषेधः। द्वित्वनिषेधस्य स्थान्यलाश्रयत्वात् स्थान्यलाश्रय विधौ स्थानिवद्भावः न भवति। अतः यदा स्थानिवद्भावः न भवति चेत्
यकारस्य अचित्वं न भवति। क्रियते, अतः यकारस्य अचित्वं भवति। यदा स्थानिवद्भावः न भवति तदानीं यकारस्य अचित्वं न भवति, नाम अचुपरकत्वं नास्ति। अचुपरकत्वं यदा नास्ति तदानीं द्वित्वनिषेधः न भवति। एवं ज्ञातव्यः। पुनः पश्यन्तु एकवारं। तत्र पङ्क्तितः अर्थः ज्ञातव्यः। आदेशः स्थानिवत् स्यात्। आदेशः स्थानिवत्, स्थानि इव, स्थानिवत्, स्थानि तुल्यः। वत् इति प्रत्ययः, तेन तुल्यं क्रिया चेत् वतिः इति तद्धितेषु एकं सूत्रं वर्तते। स्थानिना तुल्यं स्थानिवत्। वत् प्रत्ययः तुल्यार्थे आगच्छति। स्थानिना तुल्यं स्थानिवत्। अतः स्थानि अचु, अतः यदा स्थानिवत् इति वदामः अचित्वम् आगच्छति। आदेशः स्थानिवत् स्यात्। अनन्तरं किं वर्तते? अनल्विधौ न अल्विधौ। अल्विधिः अलाश्रयः विधिः अल्विधिः। अल्विधौ न स्थानिवत् भावः। अनेन पश्यन्तु, अनेन इह, अनेन सूत्रेण इह यकारस्य स्थानिवत् भावेन अचित्वम् आश्रित्य अनच इति द्वित्वनिषेधः न शङ्क्यः अनल्विधौ इति तन्निषेधात्। अत्र स्थानिवत् आदेशः इत्युक्तत्वात् अनेन इत्यस्य अर्थः सः। अनेन नाम स्थानिवत् आदेशः इत्यनेन इह सुधि उपास्यः इत्यत्र इह यकारस्य स्थानिवद्भावेन, यकारः ईकारस्थाने आगतः, अतः यकारस्य स्थानिवद्भावेन किं भवति? स्थानितुल्यधर्मः भवति। स्थानि ईकारः अचु, अतः सः धर्मः आदेशे आरोप्यते, अतः यकारस्यापि अचित्वम् आगच्छति। अतः स्थानिवद्भावेन अचित्वम् आश्रित्य यदि यकारः अचु भवति तदा अनचि च इति वर्तते। अचि न भवति, अचि द्वित्वं न भवति इत्युक्तम्। अतः अचित्वम् आश्रित्य अनचि इति द्वित्वनिषेधः न शङ्क्यः। अत्र द्वित्वनिषेधः आगच्छति इति न शङ्कनीयः, तथा सन्देहः न कर्तव्यः, शङ्का न कर्तव्या। कुतः इति चेत् अनल्विधौ इति तन्निषेधात्। अस्मिन् सूत्रे द्वितीय भागे अनल्विधौ इति वर्तते, अतः अलाश्रयविधौ स्थानिवद्भावः न भवति इति तस्य अर्थः। अत्र अलाश्रयविधिः, अत्र द्वित्वनिषेधः कथम् आगच्छति? तत्र ईकारस्य अचित्वमस्ति इति कृत्वा स्थानिनि विद्यमानस्य धर्मस्य आदेशे आरोपेण अचित्वम् आगच्छति। अतः अचित्वं स्थान्यलाश्रयधर्मः। स्थानिभूत ईकार आश्रय धर्मः अचित्वं स्थान्यलाश्रयधर्मः। अतः स्थान्यलाश्रय विधौ नाम अचित्वं स्वीकृत्य यदा द्वित्वनिषेधः न भवति इत्युच्यते, सः विधिः द्वित्वनिषेध रूपविधिः स्थान्यलाश्रय विधिः भवति। स्थान्यलाश्रय विधौ तन्निषेधात् स्थानिवद्भाव निषेधात्। तन्निषेधः नाम तस्य निषेधः, तन्निषेधः तस्य नाम कस्य? स्थानिवद्भावस्य। स्थानिवद्भाव निषेधात् स्थान्यलाश्रय विधौ नाम स्थानिभूत ईकारे विद्यमान अचित्वम् आश्रित्य प्रवर्तमानस्य विधेः
द्वित्वनिषेधरूपविधेः तन्निषेधात् स्थानिवद्भावनिषेधात् स्थान्यलाश्रयविधौ कर्तव्ये नाम द्वित्वनिषेधे कर्तव्ये स्थानिवद्भावनिषेधात् स्थानिवद्भावः यदा निषिध्यते तदानीं यकारस्य अचित्वं न भवति यदा अचित्वं न भवति तदा द्वित्वनिषेधः न आगच्छति एवं ज्ञातं वा आदेशः एकवारं तत् दर्शयामि अत्र पश्यन्तु आदौ सुधि उपास्य ईकारस्य यकारः सुध यु उपास्यः इदानीं किमुच्यते अत्र यकारः वर्तते यकारः यकारः कस्य स्थाने आगतः ईकारस्य स्थाने आगतः यकारः तत्र ईकारः वर्तते ईकारस्य स्थाने यकारः आगतः अयम् आदेशः आदेशः स्थानिवत् स्यात् इत्युक्तौ यकारः ईकारवत् स्यात् इत्यर्थः ईकारवत् नाम तस्य धर्मः ईकारे अच्युतधर्मः वर्तते अतः ईकारवत् स्यात् इत्युक्तौ अज्वत् स्यात् यदा यकारः अज्वत् भवति अच्परकत्वे अनचि अचुपरे द्वित्वं न स्यात् इत्युक्तम् अतः यकारस्य अच्त्वे पूर्वं विद्यमानस्य धकारस्य द्वित्वं न भवति यकारस्य अच्त्वे नाम यकारः तत्र कुण्डल्यां लिखामि ईकारः यदा ईकारधर्मः यकारे आरोप्यते तदानीं यकारस्य अचित्वं भवति अचिपरतः न भवति अनचिचा इत्यत्र किमुक्तम् अचिपरे न नाम यकारः यदा अचु भवति इति उच्यते तदा धकारस्य द्वित्वं न भवति तदेव तत्र उक्तम् आदेशः स्थानिवत् स्यात् स्थानिभूताचः परत्वेन अशः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये यत् न तु स्थान्यलाश्रयविधौ अदि तदनन्तरसूत्रं वर्तते तत्र अन्यदर्थः अत्र आदेशः स्थानवत् स्यात् न तु स्थान्यलाश्रयविधौ अनेन ह्यः यकारस्य अचित्वमाश्रित्य अनचि इति द्वित्वनिषेधो न शङ्क्यः इत्युक्तम् स्थानिवद्भावेन यदा यकारः स्थानिवत् भवति नाम इकारतुल्यः भवति तदानीम् इकारतुल्यत्वं नाम अचित्वम् अचुपरकत्वे अनचिचा इति द्वित्वनिषेधः न शङ्क्यः नाम तत्र द्वित्वं न भवति इति न शङ्कनीयम् कुतः न शङ्कनीयम् अनल् विधौ इति तन्निषेधात् अलाश्रय विधौ स्थान्यलाश्रय विधौ अत्र स्थानी ईकारः तदाश्रयः विधिः द्वित्वनिषेधः तदाश्रय विधि अचित्वमाश्रित्य अत्र द्वित्वनिषेधः आगच्छति अतः स्थान्यलाश्रय विधौ कर्तव्ये नाम द्वित्वनिषेधे कर्तव्ये स्थानिवद्भावः न भवति अतः यकारः ईकारवत् न भवति अत्र स्थानिवद्भावः न भवति चेत् यकारः अज्वत् न भवति यदि अज्वत् न भवति अच्परकत्वं नास्ति अच्परकत्वं नास्ति चेत् द्वित्वनिषेधः न आगच्छति द्वित्वम् आगच्छति अतः किं भवति सु इतोपि वर्तते
सामान्यतः आदौ लिखामि। शुद्ध धकारस्य द्वित्वे किं भवति? शुद्ध ध य उपास्यः इति भवति। शुद्ध ध य उपास्यः धकारस्य द्वित्वे। पुनः अन्यत् सूत्रं वर्तते, स्थानियोद्भावं अन्येन सूत्रेण पुनः वदति। एतावता अद्य पाठः समाप्यते। మీకు ఏమైనా సందేహాలు ఉంటే అడగండి, ఇప్పుడు చెప్తాను. ఒక్కసారి ఇది తెలుగులో చెప్పండి మహోదయ ప్లీజ్. ఇప్పుడు అక్కడ సుధీ ఉపాస్య, సుధీ ఉపాస్య అనే దానికి ఏమనుకున్నాము? ఇకో ఎణచి దగ్గర ఇక ఎణ్ అచి, అచి అనేది సప్తమ్యంతము కాబట్టి అజవ్యవహిత పూర్వస్య ఈకారస్య ఎణ్, ఇది అజవ్యవహిత పూర్వస్య ఇకహ ఎణ్ స్యాత్ అంటే అచ్చుకి అవయవధానముగా పూర్వమందు ఉన్నటువంటి ఇక్కుకి ఎణ్ వస్తుంది అని అర్థం చెప్పాం. కాబట్టి ఇక్కడ సుధీ ఉపాస్య అనే చోట ఉకారానికి ముందున్నటువంటి పూర్వమందున్న ఈకారము ఇక్కు, ఆ ఈకారానికి యకారం వస్తుంది అని చెప్పాం. ఈకారానికి యకారమే ఎందుకు వస్తుంది, మిగతావి ఎందుకు రావు అంటే స్థానతాంతరితం యాత్ ఈకారస్య యకారః అని చెప్పారు. అక్కడ ఈకారము ఇచేషానాం తాలు అని తాలవ్యం, అలాగే యకారం కూడా తాలవ్యం. మిగతావి యావారాల వాటిలో వకారము ఓష్యం అవుతుంది, రేఫ మూర్ధన్యం అవుతుంది, లకారం దంత్యం అవుతుంది. కాబట్టి ఈకారము తాళవ్యము, యకారము తాళవ్యము కాబట్టి ఈకార స్థానంలో యకారం వచ్చింది అని చెప్పారు. వస్తే శుద్ధ యు ఉపాస్య అయింది. ఇక్కడ తర్వాత ఏం చెప్పారు అంటే అనచిచ అనే సూత్రం చేత అచహ పరస్య ఎరహ ద్వే వాస్తః, అచ్చు కంటే పరంగా ఉన్న ఎర్రుకి ద్విత్వం వికల్పంగా వస్తుంది. ఇక్కడ శుద్ధ యులో సులో ఉన్న ఉకారం అచ్చు, ఆ అచ్చు తర్వాత ఉన్న ధకారం ఎర్రు, ఈ ధకారానికి ద్విత్వం వికల్పంగా వస్తుంది అని చెప్పాం. అదే సూత్రంలో రెండవ భాగంలో ఏమన్నారంటే అచిన, అచఃపరస్యరః ద్వే వాస్తః నతు అచి, నతు అచి అంటే అచి నభవతి, అచి ద్విత్వం నభవతి ఇత్యర్థ. అచ్చు పరంగా ఉంటే ద్విత్వం రాదు. ప్రస్తుతము అక్కడ ఈకారం స్థానంలో యకారం వచ్చింది కాబట్టి అచ్చు పరంగా లేదు, కాబట్టి ధకారానికి ద్విత్వం రావడానికి అభ్యంతరం ఏం లేదు. అయితే తర్వాత ఏం సూత్రం చెప్పారు? స్థానివద్ ఆదేశో అనల్విధౌ అని చెప్పారు. స్థానివత్ ఆదేశ, ఆదేశము స్థాని వంటిది అవుతుంది. ఇక్కడ ఆదేశము యకారం, యకారము స్థాని ఈకారం, ఈకార స్థానంలో కదా యకారం వస్తా, కాబట్టి యకారము ఈకారం వంటిది అవుతుంది అని చెప్పినట్టయితే ఈకారం అచ్చు కాబట్టి ఆ అచ్చుత్వ ధర్మం యకారమునందు ఆరోపింపబడుతోంది అన్నమాట. యకారమునకు అచ్చుత్వం ఉంటే అచ్చుపరంగా ఉంటే ద్విత్వం రాదు కదా, అనచి అని చెప్పారు కదా. నతు అచి, అచ్చుపరంగా ఉంటే ద్విత్వం రాదు అని చెప్పారు కాబట్టి ఇక్కడ ధకారానికి ద్విత్వం చేయడానికి వీలు లేదు అని శంకించడం అంటే అది. అలా సందేహించకండి, అలా సందేహపడవలసిన అవసరం లేదు అని చెప్పాడు. యకారానికి స్థానివద్భావం చేత అచత్వం వస్తే అచ్చుపరంగా ఉన్నప్పుడు ద్విత్వం రాదు కదా, కాబట్టి ధకారానికి ద్విత్వం చేయకూడదు అని అనుకుంటారేమో. అలా అనుకోకండి. ఇదే సూత్రంలో స్థానివద్ ఆదేశో అనల్ విధవు, ఆ అనల్ విధవు అని ఉంది అంటే అల్విధవు నా, అల్ అంటే స్థానియల్ అని చెప్పారు. అక్కడ స్థానిగా ఉన్నటువంటి వర్ణం, స్థానిగా ఉన్న వర్ణాన్ని ఆశ్రయించుకుని వచ్చేటువంటి విధి, ఆ విధి చేయబోయేటప్పుడు స్థానివద్భావము ఉండదు అని చెప్పారు. అంటే ఏమైంది? ఇక్కడ యకారమునకు అచ్చుత్వం ఎక్కడి నుంచి వచ్చింది?
స్థాని అయిన ఈకారం నుంచి వచ్చింది. కాబట్టి అక్కడ ఈకారము స్థాని అల్, స్థానిగా ఉన్నటువంటి అల్ అంటే వర్ణం. స్థాని అల్లు యొక్క ధర్మము అచిత్వం. ఆ అచిత్వాన్ని ఆశ్రయించుకునే ఇక్కడ ధకారానికి ద్విత్వం రాదు అని అంటున్నాం. అంచేత స్థాన్యలాశ్రయ విధి అవుతుందన్నమాట. మనకి ద్విత్వం రాదు, ద్విత్వ నిషేధము అని అనచి అనే దాంచే ద్విత్వ నిషేధము ఈ చెప్పేటువంటిది స్థానిభూతమైన ఈకారాన్ని ఆశ్రయించుకు వచ్చే విధి అవుతోంది. అలా స్థాన్యలాశ్రయ విధిలో స్థానివద్భావము ఉండదు అని చెప్పారు. స్థానివద్భావం ఉండదు అంటే యకారము ఈకారం వంటిది కాదు. యకారము ఈకారం వంటిది కాకపోతే అచిత్వం లేదు. అచిత్వం లేకపోతే అనచిచ అనే ద్విత్వ నిషేధం రాదు. ఇక్కడ మీరు గమనించాల్సింది అనచిచ అనే సూత్రము రెండింటినీ చెబుతోంది. ద్విత్వాన్ని చెబుతోంది, ద్విత్వ నిషేధాన్ని చెబుతోంది. అచ్చు కంటే పరంగా ఉన్న ఎర్రుకి ద్విత్వం వస్తోంది అని చెబుతోంది. అచ్చు పరంగా ఉంటే ద్విత్వం రాదు అనేది చెబుతోంది. అయితే మనకి అక్కడ కనపడేది అనచి అనే కనపడుతోంది, అచి నా. ఈ చ అనేది ఏం చేస్తోంది? ద్విత్వాన్ని చెప్పేదనమాట. ఆ వరుస సూత్రముల యొక్క క్రమంలో అచోరహాభ్యాం ద్వే అని దాని తర్వాత ఈ అనచిచ సూత్రం ఉందన్నమాట. అంచేత అచ్చు కంటే పరంగా ఉన్న ఎర్రుకి ద్విత్వము అని వెనకాల సూత్రంలో చెప్పారు కాబట్టి చ అనడం వల్ల ఇక్కడ కూడా అచ్చు కంటే పరంగా ఉన్న ఎర్రుకి ద్విత్వం వికల్పంగా వస్తుంది అని చెప్పారు. అంచే ద్విత్వ విధానము ఇదే సూత్రము. దీంట్లో ఉన్న అనచి అనే భాగం చేత ద్విత్వ నిషేధానికి ఇదే సూత్రం. కాబట్టి ధకారానికి ద్విత్వం వస్తోంది. సూలో ఉకారం అచ్చు, అచ్చు తర్వాత ఉన్న ధకారం ఎర్రు కాబట్టి ద్విత్వం వస్తోంది. ఎప్పుడైతే యకారము స్థాని వంటిది అవుతుంది అన్నామో అప్పుడు అచిత్వం ఉంది కాబట్టి అచిత్వాన్ని ఆశ్రయించి ద్విత్వ నిషేధం వస్తోంది అని చెప్పాం. మళ్ళీ ఏమన్నాము? అనల్విధవు అని ఉంది. అనల్విధవు అంటే అలాశ్రయ విధి యందు స్థానివద్భావము ఉండదు అని అర్థం. ఇక్కడ ఈ అచిత్వం అనేది అల్లును ఆశ్రయించుకు వచ్చినటువంటి ధర్మం. ఎందుకంటే ఆ ఈకారం వచ్చు కాబట్టి ఆ అచిత్వాన్ని యకారం మందు ఆరోపిస్తున్నాం. కాబట్టి ఈ విధి స్థాన్యలాశ్రయ విధి అవుతోంది. స్థాన్యలాశ్రయ విధిలో స్థానివద్భావము ఉండదు. అందువల్ల ఏమైంది? స్థానివద్భావం లేకపోతే యకారము స్థాని వంటిది కాదా అంటే అచ్యుత్వం లేదు. అచ్యుత్వం లేకపోతే ద్విత్వ నిషేధం రాదు. కాబట్టి ద్విత్వం వస్తుంది. వస్తే సుధుధు యు ఉపాస్య అని అవుతుంది. ఇంకా ఇక్కడ అనల్విధం అనే చోట చాలా విశేషం ఉంది. కొంచెం ప్రస్తుతం ఇది చదవండి, తర్వాత మళ్ళీ చెప్పుకుందాము. ఇవాటికి ఇక్కడ ఆపేద్దాం. తెలిసిందా?